श्रीमद् वाल्मीकि रामायणम् अयोध्याकाण्डम् षोडशाधिक शततमः सर्गः। इङ्गितज्ञेन रामेण सहचरिमुनिकुल माश्रमान्तर जिगमिषु विलोक्य जिगमिषा कारणं प्रति पृष्टो कुलपतिः करादिराक्षसेभ्यः सम्प्राप्तं दुस्सहोपद्रवं तत्कारणत्वेन उपन्यस्य सगुणो अन्यत्र गमने अभ्यनुज्ञामयाचत कृतानुज्ञश्च रामः सुबहुमानं तान् विसृज्य स्वाश्रमं प्रविवेश। प्रतियाते तु भरते वसन् रामस्तदा वने लक्षयामास सोद्वेगम् अथौत्सुक्यं तपस्विनाम्। एतत्र चित्रकूटस्य पुरस्तात्तापसाश्रमे राममाश्रित्य निरतास्तानलक्ष्य दुःसुकान् अदुत्सुकान् नयनैर्भ्रुकुटीभिश्च रामं निर्दिश्य शङ्किताः अन्योन्यमुपलभ्य उपजल्पन्तः शनैश्चक्रुमितः कथाः। तेषामौत्सुक्यमालक्ष्य रामस्वात्मनि शङ्कत कृताञ्जलिरुवाचेदत् वृषिं कुलपतिं ततः। न कथित् भगवन् किञ्चित् पूर्ववृत्तम् इदं मयि दृश्यते विकृतं येन विक्रियन्ते तपस्विनः। प्रमादाचरितं किञ्चित् कच्छिन्नावरजस्य मे लक्ष्मणस्यर्पितम् अर्पितभिर्दृष्टं नानुरूपं महात्मनः। कच्चित् शुश्रूषमानावह शुश्रूषणपरामयि प्रमदाभ्युचितां वृत्तिं सीतायुक्तां न वर्तते। अबार्षजिरया वृद्धस्तपसा च जरां गतः। वेपमान इवोवाच रामं भूततया परं कुतः कल्याणसत्त्वायाः कल्याणाभिरते सदा चलनं तात वै देह्यास् तपस्विषु विशेषतः। त्वन्निमित्तमिदं तावत् तापसान् प्रतिवर्तते रक्षोभ्यस्तेन संविघ्ना कथयन्ति मितः कथाः। रावणावरजः कश्चित् स्वरो मता नामेह राक्षसः उत्पाट्य तापसान् सर्वान् जनस्थाननिवासिनः। दृष्टश्च जितकाशी च नृशंसः पुरुषातकः अवलिप्तश्च पापश्च त्वां च तात न मृष्यते। त्वं यदा प्रभृति ह्यास्मिन्नाश्रमे तात वर्तसे तदा प्रभृतिरक्षासि विप्रकुर्वन्ति तापसान् दर्शयन्ति हि बीभत्सैः क्रूरैर्भीषण कैरपि नानारूपैर्विरूपैश्च रूपैरसुखदर्शनैः अप्रशस्तैरशु शुचिभिः संप्रयुज्य च तापसान् प्रतिघ्नन्त्य परान् क्षिप्रम् अनार्याः पुरतस्थितान् तेषु तेष्वाश्रमस्थानेषु तेन वबुद्धमवलीय च रमन्ते तापसान् तत्र नाशयन्तो अल्पचेतसः। अवक्षिपन्ति युग्भाण्डान् अग्नीन् सिञ्चन्ति वारिणा कलशांश्च प्रमर्दन्ति हवने समुपस्थिते धर्तुरात्मभिराविष्टान् आश्रमान् प्रजिहासवः गमदान्यान्यदेशस्य चोदयन्त्युपयुषयोद्यमाम्
तत्पुरा रामश शारीरी मुपहिंसां तपस्विषु दर्शयन्ति हि दृष्टास् दुष्टास्ते त्यक्ष्याम इममाश्रमं बहुमूलफलं चित्रम् अविदूरादितो वनम् अश्वस्याश्रममेवाहं श्रयिष्ये सगणः पुनः परस्त्वमयि करस्त्वमयि करस्त्व करस्त्वय्ययि करस्त्वय्यपि चायुक्तं पुरा राम प्रवर्तते महास्वाभिरितो गच्छ यदि बुद्धिः प्रवर्तते सकलत्रस्य सन्देहो नित्यं युक्तस्य राघव समर्थस्यापि सहितो वासो दुःखमिहाद्यते इत्युक्तवन्तं रामस्तं राजपुत्रस्तपस्विनं न शशाको कोतरैर्वाक्यैरवबुद्धं समुत्सुकम् अभिनन्द्य समापृच्छ्य समाधाय च राघवं न जगामाश्रमं त्यक्त्वा कुलैः कुलपतिः सह रामः सन्धाद्य ऋषिगणां मनुगमनोदेशात् तस्मात् कुलपतिमभिवाद्य ऋषिं सम्यक् प्रीतैस्तैरनुमत उपदिष्टार्थः पुण्यं वासाय स्वनिलय मुपसंपेदे आश्रमं ऋषिविरहितं प्रभुः क्षणमपि न जहौ स राघवः राघवं हि सततमनुगतास्तापसाश्चार्षचरिते धृतगुणाः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अयोध्याकाण्डे षोडशाधिकशततमः सर्गः।